नमस्ते प्रिय प्रेक्षकः। अत्र श्रीमदा वेदव्यासेन विरचितायाः श्रीमद्भगवद्गीतायाः ध्यानयोगमिति षष्ठतम अध्यायात् समुद्धृतः 33 श्लोकः अहमत्र पठामि। अर्जुनः उवाच योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वा स्थितिं स्थिराम्। अथ श्लोकस्य पदच्छेदः। यः अयं योगः त्वया प्रोक्तः साम्येन मधुसूदन एतस्य अहं न पश्यामि चञ्चलत्वात् स्थितिं स्थिराम्। अनन्तरमन्वयः। अर्जुनः उवाच भो मधुसूदन साम्येन यः अयं योगः त्वया प्रोक्तः एतस्य स्थितां चञ्चलत्वात् अहं न पश्यामि। अन्ते सारांशश्च। अर्जुनः इत्थं भगवन्तं कृष्णं प्रति पृच्छति। भो मधुसूदन कृष्ण समत्वबुद्ध्या भवता उपदिष्टं सर्वत्र समदर्शनमिति योगं मनसः चाञ्चल्यहेतोः स्थिरतया तिष्ठति इति अहं शङ्के। इति श्लोकस्य सारांशः। धन्यवादः।